सर्वेभ्यः नमो नमः। सभी शिक्षक गण को नमस्ते। आज हम लोग इस संस्कृत कार्यशाला में हम लोग रचनात्मक शिक्षण के ऊपर विचार विमर्श करेंगे। संप्रति सर्वे शिक्षकाः दूर सुदूरतः आगत्य इत्यत्र समुपस्थिताः सन्ति। एतत् संदर्भे अद्य संस्कृतस्य कार्यशालायाः प्रधानविषयः रचनात्मकं शिक्षणम् अस्ति। शिक्षकवृन्दाः रचनात्मक शिक्षणं संदर्भे बहवः सम्बन्धाः च अनेकानि उद्देश्यानि सन्ति। रचनात्मकं शिक्षणं सर्वप्रथम रचना शब्दः रच प्रत्ययने धातोः सम्पद्यते। प्रत्ययेन कृतेन रचना शब्दः रचना सम्प्रति सर्वेभ्यः मानवेभ्यः च छात्रेभ्यः शिक्षा जगति आवश्यकं वर्तन्ते। वस्तुतः हमारे सभी शिक्षकगण ध्यान देंगे, वर्तमान शिक्षा प्रणाली में बच्चों के लिए एवं शिक्षकों के लिए भी रचना बहुत आवश्यक है, चाहे मौखिक रचना हो या लिखित रचना हो। आज से पहले शिक्षण काल में, पुरा युग में केवल मौखिक रचना होती थी और जिस मौखिक रचना के माध्यम से गुरुकुल में छात्र सुन करके याद करते थे, गुरु से शिक्षा लेते थे, अर्जित करते थे, तो इसलिए उनका ध्यान केंद्रित रहता था उस शिक्षण के प्रति कि गुरु क्या बोल रहे हैं, हमारे पढ़ाने वाले शिक्षक क्या बोल रहे हैं। आज वर्तमान में ज़्यादा बच्चे लिखने के ऊपर विश्वास करते हैं, लिख लिख करके कॉपी में रखते हैं। तो आज ये आवश्यकता है हम लोगों की वर्तमान शिक्षा प्रणाली के लिए कि हम लेखन क्रम का, रचनात्मक शिक्षण का ज़्यादा विकास करें। अब देखेंगे, सबसे पहले रचना शब्दस्य सम्प्रति रचना सज्जीकरणं लेखनं निर्माणं क्रमबद्ध कार्यं वा इति। रचनायां मानवः स्वविचाराणाम् अभिव्यक्ति मुख्यतः भाषणेन लेखनेन च करोति। रचनायाः सज्जीकरणं भवति, लेखनं कार्यं भवति, निर्माणं कार्यं भवति, क्रमबद्धं कार्यं। तो रचना सज्जीकरणं सम्प्रति सज्जीकरणं रचनायाः छात्राः च शिक्षकाः सज्जीकरणं सज्जीकृत्वा कार्यं करोति। निर्माणं स्वप्रत्युत्पन्नमतित्वेन निर्माणं कार्यं कुर्वन्ति छात्राः च शिक्षकाः। एतदर्थम् आवश्यकं वर्तन्ते रचना, येन छात्राः मौखिक लिखित रचना लेखने समर्थाः स्युः। सम्प्रति स्वविचाराणां मानवः च छात्राः स्वविचाराणाम् अभिव्यक्ति मुख्यतः भाषणेन करोति तदा च शोभनं भवितुमर्हति। केचन छात्राः सन्ति वा शिक्षकाः सन्ति ये केवलं लेखनकार्यं कुर्वन्ति, लेखनकार्ये समर्थाः भवन्ति, परञ्च वदनकाले ते समर्थाः शिक्षकाः वा बालकाः न भवन्ति। परञ्च आवश्यकं वर्तन्ते सम्प्रति शिक्षा जगति, शिक्षा प्रणाल्यां यतः सर्वे भाषणे समर्थाः भवेयुः इति आवश्यकं वर्तते, येन पुरा युगे समर्थाः भवेयुः सर्वे। यद्यपि सम्प्रति एतदर्थं रचना अपि द्विविधा भवति, मौखिक रचना, लिखित रचना। तो मौखिक रचना, पूर्वं मौखिक रचनायाः आवश्यकताः सन्ति। मौखिक यथा हि बेकर महोदयेन उक्तं, संभाषणकला विचक्षणा मतिं प्रसादयति, प्रत्युत्पन्नमतिं प्रसादयति। यदि भवतः मस्तिष्के ये केचन शब्दाः आगच्छन्ति प्रत्युत्पन्नमतित्वेन, तेन स्वविचारेण, स्वमाध्यमेन, स्वकलया भवन्तः निर्माणं कुर्वन्ति। एतदर्थं सम्प्रति शिक्षा जगति
रचना आवश्यकं वर्तन्ते। छात्रा पत्रलेखनं कार्यं, वाक्यनिर्माणं, क्रमबद्धकार्यं, संस्कृते अनुवादम् इत्यादयः। यत्किञ्चिदपि विषये 10 वाक्यानि छात्राः लेखनादि कार्याणि कुर्वन्ति। यतोहि ते समर्थाः स्युः छात्राः, यतः स्वमस्तिष्केन चिन्तित्वा कार्यं कुर्वन्ति वा लेखनादिकं कार्यं कुर्वन्ति। एतदर्थं मौखिकरचना आवश्यकं। ततः परं स्वबुद्ध्या सचिन्तित्वा लेखनरचना कुर्वन्ति, लिखितरचना कुर्वन्ति। परञ्च मौखिकरचना आत्मप्रकाशनं तु काचित् स्वतन्त्र प्रक्रिया अस्ति। मौखिकरचना स्वतन्त्र प्रक्रिया अस्ति। भवन्तः मस्तिष्के ये केचन शब्दाः आगच्छन्ति तान् शब्दान् चिन्तयित्वा भवान् वदन्ति, शिक्षकाः वा छात्राः वदन्ति। एतदर्थं ते स्वतन्त्र प्रक्रिया अस्ति। स्वतन्त्ररूपेण स्वमस्तिष्के चिन्तयित्वा शिक्षकाः वदन्ति, छात्राः शृण्वन्ति च। एतदर्थम् आवश्यकम् अस्ति मौखिकरचना अपि च लिखितरचना अपि आवश्यकं सन्ति। पूर्वं मौखिकं, ततः परं लिखितं रचना, तथा अग्रे विचारं सर्वे करिष्यामः। धन्यवादः।